तर्हि पुनरेकवारं भवतीनां च स्वागतम् अभिनन्दनं। पुस्तकं सर्वे पश्यन्तः सन्ति मन्येऽहं। दृश्यते पुस्तकं दृश्यते। दृश्यते। शोभनं। दृश्यते महोदय। 30 अधिक 100तमः अभ्यासः पुनः अस्माकम् अद्य प्रारभते। कथायां वर्तमानकालिक्रियाणां भूतकाले परिवर्तनं। पूर्वं वयं वर्तमानकालिक्रियाणां प्रयोगं कृतवन्तः, पुनः भूतकालिक्रियाणामपि प्रयोगं कृतवन्तः। इदानीं कथामाध्यमेन वयं प्रयोगं कुर्मः। अहं वर्तमानकालिक्रियां वदामि, क्रियां भवन्तः तत्र परिवर्तनं कुर्वन्तु। यथा एकः काकः अस्ति, तर्हि अस्ति अत्र अस्ति, तर्हि किं भविष्यति? एकः काकः आसीत्। आसीत्। सः तृषितः भवति। सः तृषितः अभवत्। अभवत्। शोभनम्। सः जलस्य अन्वेषणं करोति। सः जलस्य अन्वेषणम् अकरोत्। अकरोत्। शोभनम्। सर्वत्र पश्यति। सर्वत्र अपश्यत्। अपश्यत्। कुत्रापि जलम् एव न अस्ति। कुत्रापि जलम् एव न आसीत्। न आसीत्। शोभनम्। सः सर्वत्र भ्रमति। सर्वत्र अभ्रमत्। अभ्रमत्। शोभनम्। सुदूरं गच्छति। सुदूरम् अगच्छत्। एकं घटं पश्यति। एकं घटम् अपश्यत्। जलं पातुं न शक्नोति। जलं पातुं न अशक्नोत्। शोभनम्। सः एकम् उपायं चिन्तयति। सः एकम् उपायम् अचिन्तयत्। शिलाखण्डान् आनयति। शिलाखण्डान् आनयत्। आनयत्। शिलाखण्डान् आनयत्। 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 अधन अधन अ इत्युक्ते न आनयत्। अतः आनयत्। घटे स्थापयति। घटे अस्थापयत्। शोभनम्। पुनः बहुशिलाखण्डान् आनयति। आनयत्। बहुशिलाखण्डान् आनयत्। आनयत्। शोभनम्। घटे स्थापयति। घटे अस्थापयत्। जलम् उपरि आगच्छति। जलम् उपरि आगच्छत्। काकस्य आनन्दः भवति। काकस्य आनन्दः अभवत्। काकः सन्तोषेण जलं पिबति। काकः सन्तोषेण जलम् अपिबत्। स्वनीडं गच्छति। स्वनीडम् अगच्छत्। सुखेन जीवनं यापयति। सुखेन जीवनम् अयापत्। अयापयत्। अयापयत्। शोभनम्। अयापयत्। तर्हि अस्ति आसीत्, भवति अभवत्, करोति अकरोत्। एवं प्रकारेण अस्य पाठस्य अर्थमपि वयं ज्ञातवन्तः मन्येऽहं। यथा अत्र निर्दिष्टमस्ति, एकः काकः अस्ति, एकः काकः आसीत्। कः आसीत्? काकः आसीत्। सः तृषितः अभवत्। कः तृषितः अभवत्? काकः तृषितः अभवत्। तृषितः अर्थात् पिपासु। पिपासु। सः जलस्य अन्वेषणम् अकरोत्। कः जलस्य अन्वेषणम् अकरोत्? काकः। सर्वत्र अपश्यत्, कुत्रापि जलम् एव न आसीत्।
सः सर्वत्र भ्रमत् सुदूरम् अगच्छत् एकं घटम् अपश्यत् जलं पातुं न अशक्नोत् सः एकम् उपायम् अचिन्तयत् शिलाखण्डान् आनयत् घटे अस्थापयत् पुनः बहुशिलाखण्डान् आनयत् घटे अस्थापयत् जलम् उपरि आगच्छत् काकस्य आनन्दः अभवत् काकः सन्तोषेण जलम् अपिबत् स्वनीडम् अगच्छत् सुखेन जीवनम् अयापयत्। बहु सम्यक् कथा अस्ति। इयं कथा स्मरणीया लघुकथा अस्ति। एवं यदि कथा स्मरणे भवति लघु लघु बालान् वयं श्रावयामः, तेन बालाः प्रेरिताः भवन्ति। सम्यक् कथायां ज्ञानमस्ति। कथामाध्यमेन वयं लङ्लकारस्य प्रयोगं कृतवन्तः। सम्यक् यथा अत्रापि अस्ति, एकः काकः आसीत्, सः तृषितः अभवत्, है न। सः जलस्य अन्वेषणम् अग्रे किं भविष्यति वदतु, अभ्यासं करोतु। अकरोत् सर्वत्र अपश्यत् अपश्यत् कुत्रापि जलम् एव न आसीत्। सम्यक् सर्वत्र अपश्यत् सुदूरम् अगच्छत् अग्रे एकं घटम् अपश्यत् अग्रे जलं पातुं न अशक्नोत् सः एकम् उपायम् अचिन्तयत् अग्रे शिलाखण्डान् आनयत् सम्यक् अग्रे जलम् उपरि आगच्छत् अस्थापयत् जल के ऊपर अस्थापयत् अग्रे जलम् उपरि आगच्छत् काकस्य आनन्दः आगच्छत् काकस्य आनन्दः अभवत् अग्रे काकः सन्तोषेण जलम् अपिबत् स्वनीडम् अगच्छत् सुखेन जीवनम् अयापयत्। इदानीम् 31+100तमः अभ्यासः कथायां वर्तमानकालिक्रियाणां भूतकाले परिवर्तनं तदेव अस्ति वा भिन्नः अस्ति, भिन्ना कथा अस्ति। तर्हि वदतु, स्वयं प्रयोगं करोतु, वदतु। कश्चन बालकः अस्ति, कश्चन बालकः आसीत्। सः वदतु, केवलं लङ्लकार। सः आलसः आसीत्। सः प्रतिदिनं समयेन विद्यालयं न अगच्छत्। एकदा सः उद्यानम् अगच्छत्। तत्र एकं काकम् अपश्यत्। सः काकं क्रीडार्थम् आह्वयत्। काकः अवदत्, मम समयः नास्ति इति। नासीत् भूतकाले अच्छा, न आसीत् नासीत्। इसको भी चेंज करेंगे, चेंज तो करना है ना। लट लकार में है नास्ति, इसको अच्छा भूतकाल में बोलना है। सम्यक वदतु। नहीं, जैसे किसी के कहे हुए को जैसे इंग्लिश में इन्वर्टेड कॉमा वाले को नहीं बदलते। काकः वदति मम समयः नास्ति। कौवा बोल रहा है कि मम समयः नास्ति। भाव भी देखना है, अंडरलाइन नहीं है, मेरा समय नहीं है ऐसा। काकः वदति मम समयः नासीत् इति अनन्तरं स एकं शुकम् अपश्यत्। जैसे ना सबको अंडरलाइन किया है पर इसको नहीं किया है, दिला दिया, बहुत धन्यवाद सोनू, वही मेरे को भी ध्यान नहीं था। हाँ, अंडरलाइन जो किया हुआ है सम्यक तदेव वक्तव्यं। शोभनम्। मम ध्यानात्
अनन्तरं हाँ अनन्तरं सः एकं शुकम् अपश्यत्। हाँ बालकः शुकं क्रीडार्थम् आहवयत्। शुकः अपि मम समयः नास्ति इति अवदत्। हाँ अनन्तरम् एकां पिपीलिकाम् अपश्यत्। क्रीडार्थम् आहवयत्। तदा पिपीलिका अपि समयः नास्ति इति अवदत्। बालकः सर्वम् अशृणोत्। तस्य लज्जा अभवत्। सर्वे स्वस्वकार्ये निरताः इति अजानात्। हैं? सम्यक्? अजानन अति हैं? अजानात् अजानात्। हाँ, अजानात् हाँ सम्यक्। विद्यालयं समयेन अगच्छत्। सम्यक् अपठत् च। शोभनम् अगच्छत् अपठत् सम्यक। तो इसका अर्थ भी समझ में आ गया होगा सभी को। ऐसा तो नहीं है कि किसी को अर्थ ही नहीं समझ में आया। एवं तो नास्ति अर्थात तो अवगम्यते। कश्चन बालकः आसीत्, कोई बालक था। हाँ? वह कैसा था? बहुत आलसी। सः आलसः आसीत्। सः प्रतिदिनं समयेन विद्यालयम् अगच्छत्। एकदा सः उद्यानम् अगच्छत्। तत्र एकं काकम् अपश्यत्। सः काकं क्रीडार्थम् आहवयत्। काकः अवदत् मम समयः नास्ति इति। अनन्तरं सः एकं शुकम् अपश्यत्। बालकः शुकं क्रीडार्थम् आहवयत्। शुकः अपि मम समयः नास्ति इति अवदत्। अनन्तरम् एकां पिपीलिकाम् अपश्यत्। पिपीलिका अर्थात् चींटी। क्रीडार्थम् आहवयत् च। तदा पिपीलिका अपि वदति समयः नास्ति इति वदति अवदत्। बालकः सर्वम् अशृणोत्। तस्य लज्जा अभवत्। सर्वे स्वस्वकार्ये निरताः इति अजानात्। कः अजानात्? बालकः। कि सर्वे स्वकार्ये निरतः स्वस्वकार्ये निरताः सन्ति इति बालकः जानाति। विद्यालयं समयेन अगच्छत्। सम्यक् अपठत् च। तु किं भवति? कदाचित् सत्सङ्गत्या ज्ञानं भवति। अन्यान् यदा पश्यामः प्रेरणा लभते। वयं प्रेरिताः भवामः। सर्वे पश्यति, एषः बालकः चिन्तयति, पश्यति, अरे काकं यदि अहम् आह्वयामि तु काकः वदति समयः नास्ति। पुनः शुकम् अहं वदामि क्रीडार्थम् आह्वयामि, शुकः वदति किं वदति शुकः? समयः नास्ति, मम समयः नास्ति। एवमेव पिपीलिकां पश्यामि, पिपीलिकां वदामि, सापि वदति समयः नास्ति। अर्थात सर्वे स्वस्वकार्ये निरताः सन्ति। अहमेव रिक्तः। अतः सः चिन्तितवान्, ओ एवं वा, अहमपि विद्यालयं गच्छामि। तो सः अपि समयेन विद्यालयम् अगच्छत्। अनन्तरं सम्यक् अपठत्। अतः स्वकार्यं समयेन कुर्मः। एवमेव अत्रापि तथैव अस्ति। अभ्यासः अभ्यस्तव्यः अस्माभिः। अग्रे तृतीयस्तबकः प्रारभते। द्वितीयः पाठः। तृतीयस्तबकः द्वितीयः पाठः। तवतु प्रयोगाः। यथा वयं भूतकाले अगच्छत्, अपठत्, अवदत् एवं वदामः खलु, क्रियाप्रयोगं कुर्मः। किन्तु क्रियास्थाने यदि
तवतु प्रत्ययस्य प्रयोगं कुर्मः तथापि वाक्यं शुद्धं भवति। बालकः विद्यालयम् अगच्छत्, अत्र लङ्लकार क्रिया अगच्छत्, किन्तु यदि अगच्छत् स्थाने गतवान् यदि वदामः चेत् वाक्यं शुद्धं भविष्यति, समस्या नास्ति। अहं लङ्लकारस्य प्रयोगं करोमि, भवन्तः भवत्या तवतु प्रत्ययस्य, तु पुल्लिङ्गे भवति गतवान्, स्त्रीलिङ्गे गतवती, पठितवान् पठितवती, लिखितवान् लिखितवती। अग्रे अभ्यासमपि कुर्मः। अहं लङ्लकारस्य प्रयोगं करोमि, भवत्या तवतु प्रयोगं कुर्वन्तु। बालकः विद्यालयम् अगच्छत्, वदतु। बालकः विद्यालयं गतवान्। बालिका विद्यालयम् अगच्छत्। बालिका विद्यालयं गतवती। छात्रः पत्रम् अलिखत्। छात्रः पत्रं लिखितवान्। लिखितवान्, शोभनम्। छात्रा पत्रम् अलिखत्। छात्रा पत्रं लिखितवती। शोभनम्। भूतकाले पास्ट टेन्स मध्ये वयं प्रयोगं कुर्मः। तु अत्र बहवः अथवा बह्व्यः क्रियाः सन्ति। एवं वदामः चेत् बहूनि क्रियापदानि सन्ति अथवा बह्व्यः क्रियाः सन्ति। तु लङ्लकारे अहं वदामि, तवतु प्रत्यये भवत्यः भवन्तः च सर्वे वदन्तु। सम्यक्। अगच्छत्, गतवान् गतवती। शोभनम्। अनमत्, नतवान् नतवती। अपिबत्, पीतवान् पीतवती। अनयत्, आनीतवान् आनीतवती। नहीं आनयत् न वदामि, अनयत्। आनीतवती। नीतवान्, निप्रापणे धातु दृश्यते वा न? ओ, नीतवान् नीतवती दृश्यते पुस्तकम्। हाँ, नीतवान् नीतवती। अवदत्, उदितवान् उदितवान् उदितवती। अकरोत्, कृतवान् कृतवती। अशृणोत्, श्रुतवान् श्रुतवती। ऐच्छत्, अच्छत् इष्टवान् इष्टवती। ऐच्छत् इष्टवती। मैंने इच्छा किया, उसी को इष्टवान इष्टवती। अपश्यत्, दृष्टवान दृष्टवान् दृष्टवती। अपृच्छत्, पृष्टवान पृष्टवान् पृष्टवती। अस्पृशत्, पृष्टवान् स्पृष्टवती। स्पृष्टवती। अनश्यत्, नष्टवान् नष्टवती। अपठत्, पठितवान् पठितवती। शोभनम्। आहसत्, हसितवान् हसितवती। अपतत्, पतितवान् पतितवती। अखादत्, खादितवान् खादितवती। अधावत्, धावितवान् धावितवती। अचलत्, चलितवान् चलितवती। अलिखत्, लिखितवान् लिखितवती। शोभनम्। अकुप्यत्, कुपितवान् कुपितवती। अयाचत्, याचितवान् याचितवती। शोभनम्। अचोरयत्, चोरितवान् चोरितवती। अस्थापयत्, स्थापितवान् स्थापितवती। प्रेषयत्, प्रेषितवान् प्रेषितवती। अक्षालयत्, क्षालितवान् क्षालितवती। अचिन्तयत्, चिन्तितवान् चिन्तितवती। अरक्षत्। रक्षितवान् रक्षितवती।
बहुशोभनम् उत्तमम्। सर्वेषां क्रियापदानाम् अर्थं जानन्ति एव, कुत्रापि शङ्का तु नास्ति। नास्ति। चलामः अग्रे। चलतु। पुल्लिङ्गे प्रयोगं कुर्मः क्तवतु प्रत्ययस्य। सम्यक्। वान् पुल्लिङ्गे वान् भवति, यथा आगतवान्, गच्छत् अगच्छत्, अगच्छत् गतवान्, आगच्छत् आगतवान्। बालकः विद्यालयम् अगच्छत्। वदतु। बालकः विद्यालयं गतवान्। बालकः विद्यालयं गतवान्। पुत्रः पत्रम् अलिखत्। पुत्रः पत्रं लिखितवान्। पुत्रः पत्रं लिखितवान्। शोभनम्। अग्रे अस्ति सः अहसत्। पुस्तकं पठितवान्। सः हसितवान्। किञ्चित् तिष्ठतु। छात्रः पुस्तकं लिखितवान्, पुत्रः पठितवान्। पुत्रः पत्रं लिखितवान्, छात्रः पुस्तकं पठितवान्। शोभनम्। अग्रे सः अहसत्। सः हसितवान्। उत्तमम्। अग्रे अस्ति मूर्खः अनिन्दत्। निन्दितवान्। निन्दितवान्। मूर्खः निन्दितवान्। शोभनम्। अग्रे अस्ति युवकः अक्रीडत्। युवकः क्रीडितवान्। क्रीडितवान्। अग्रे अस्ति सिंहः अगर्जत्। सिंहः गर्जितवान्। गर्जितवान्। सुरेशः अचलत्। सुरेशः चलितवान्। वानरः फलम् अखादत्। वानरः फलं खादितवान्। गणेशः अपतत्। गणेशः पतितवान्। गणेशः पतितवान्। मृगः अधावत्। मृगः धावितवान्। सर्वत्र वान् वान् इति पुल्लिङ्गे भवति। हिंदी भाषायां वदामः बालक विद्यालय गया, किंतु वही संस्कृत में बालकः विद्यालयम् अगच्छत् बोलेंगे तो भी सही है, और यदि बालकः विद्यालयं गतवान् तथापि शुद्धमस्ति। छात्रः पुस्तकम् अपठत्, शुद्धमस्ति। छात्र पुस्तक पढ़ा, अथवा छात्र पुस्तकं पठितवान् यदि बोलेंगे तो भी सही ही होगा। तथैव अलिखत् लिखितवान्, हसितवान् निन्दितवान् बहु सम्यक् प्रयोगः वर्तते। युवकः क्रीडितवान्, सिंहः गर्जितवान्, सुरेशः चलितवान्, वानरः फलं खादितवान्, गणेशः पतितवान्, धावितवान्। वान् वान् कृते सति वयं भूतकालस्य प्रयोगं कुर्मः। शॉर्टकट फॉर्मूला अस्ति, बहु शीघ्रं भवति। एवं प्रकारेण स्त्रीलिंगे वति, अन्तिमे वति भवति अवशिष्टं। पुल्लिंगे तु वान्, किन्तु स्त्रीलिंगे वति। बालिका विद्यालयम् अगच्छत्। वदतु। बालिका विद्यालयं गतवती। बालिका विद्यालयं गतवती। छात्रा पुस्तकम् अपठत्। छात्रा पुस्तकं पठितवती। पुत्री पुत्रं क्षम्यतां, पुत्री पत्रम् अलिखत्। पुत्री पत्रं लिखितवती। सा अहसत्। सा हसितवती। मूर्खा अनिन्दत्। मूर्खा निन्दतवती। निन्दितवती। कुत्रापि लिखे मम लेखने दोषः यदि भविष्यति तर्हि सूचयन्तु निश्चयेन। अग्रे बाला अक्रीडत्। बाला क्रीडितवती। बाला क्रीडितवती। सिंही अगर्जत्। सिंही गर्जितवती। रमा अचलत्। रमा चलितवती।
अजापर्णम अखादत, अजापर्णम अजापर्णम खादितवती, खादितवती, महिला अपतत, महिला महिला पतितवती, पतितवती। महिला पतितवती। शोभनम्। अग्रे वाक्यमस्ति उषा अधावत्, उषा धावितवती, उषा धावितवती, उषा धावितवती। शोभनम्। इदानीं केवलं भवत्यः उक्तवतु प्रत्ययस्य कृते प्रयोगं कृत्वा वाक्यानि वदतु। बालिका विद्यालयं गतवती, वदतु उपरीतः। लड़की विद्यालय गई, अनुवाद करिए। उक्तवतु बालिका विद्यालयं गतवती, हाँ, छात्र पुस्तक पढ़ी, छात्रा पुस्तकं छात्रा नहीं, पठितवती, छात्रा, हाँ छात्रा। छात्रा। पुत्री पत्र लिखी, पुत्री पत्रं लिखितवती, बहुत अच्छा। वह हंसी, सा हसितवती, सा हंसी। मूर्खा निंदा की, मूर्खा निंदितवती, बाला खेली, बाला क्रीडितवती, सिंही गर्जी, सिंही गर्जितवती, रमा चली, रमा चलितवती, आजा अर्थात बकरी पत्ता खाई, अजापर्णम खादितवती, महिला गिरी, महिला पतितवती, उषा दौड़ी। उषा धावितवती। अर्थात सर्वत्र स्त्रीलिंगे वती भवति, अंतिमे हर जगह जो है स्त्रीलिंग में किम भवति, वती। अब पुल्लिंगे वान, गतवान, पठितवान, लिखितवान, हसितवान, खादितवान, गतवान, गर्जितवान, चलितवान, धावितवान। किंतु स्त्रीलिंगे ध्यानं दातव्यं, वती अंतिमे अवशिष्टं भवति, वती एव अवशिष्टा भवति। गतवती, पठितवती, लिखितवती, खादितवती, हसितवती, निंदितवती, क्रीडितवती, गर्जितवती, चलितवती, खादितवती, अति पतितवती, धावितवती। बहु सरलम् अस्ति। अग्रे वयं पुनः प्रयोगं कुर्मः लङ् लकारतः तवतु प्रत्ययान्ते परिवर्तनम्। पुल्लिंगे स्त्रीलिंगे एकवचने। सा पूर्वं पुल्लिंगे सः पुस्तकम् अपठत्, सः पुस्तकं पठितवान्, सा पुस्तकम् अपठत्, सा पुस्तकं पठितवती, त्वं पुस्तकम् अपठः, त्वं पुस्तकं पठितवान्। हाँ, अब यहाँ ये अत्र ध्यानं दातव्यं, पुल्लिंगे पठितवान्, किन्तु त्वं पुस्तकम् अपठः। वदतु स्त्रीलिंगे। स्त्रीलिंगे पुस्तकं पठितवती, आम् शोभनम्, अहं पुस्तकम् अपठम्। अहं पुस्तकं पठितवान्, हाँ, अहं पुस्तकं पठितवती। उत्तमम्। किम् अस्ति, यदा अहं त्वम् इति प्रयोगः भवति तदा यथा पुल्लिंगे पठितवान् स्त्रीलिंगे पठितवती तथैव प्रयोगः भवति, किन्तु लङ्लकारे त्वं पुस्तकम् अपठः पुल्लिंगेपि अपठः और स्त्रीलिंगेपि। स्त्रीलिंगे अपि। किन्तु तवतु प्रत्ययस्य यदा प्रयोगं कुर्मः तत्र वान् भवति पुल्लिंगे, स्त्रीलिंगे वति। त्वं पठितवान्, त्वं पठितवती, त्वं भोजनं कृतवान्। गोविन्द अस्ति, गोविन्दः नास्ति। अस्ति अस्ति। हाँ, गोविन्दः वाक्यम् उक्तवान्। पार्वती महोदया वाक्यम् उक्तवती। गोविन्दः त्वम् उक्तवान्, महोदया त्वम्
उक्तवती यहाँ उक्तवती अत्र प्रयोगः भवति। स्त्रीलिङ्गे उक्तवती, पुल्लिङ्गे उक्तवान् इति ध्यानेन द्रष्टव्यं भवति। पुल्लिङ्गे स्त्रीलिङ्गे किञ्चित् परिवर्तनम् अस्ति। पठितवान् तु एकवचने भवति, किन्तु द्विवचने पठितवन्तौ। तथैव स्त्रीलिङ्गे पठितवत्यौ, पुल्लिङ्गे पठितवन्तौ, द्विवचने स्त्रीलिङ्गे पठितवत्यौ। लङ्लकारे अपठत् अपठतां वदामः, द्विवचने अपठतां। तथा तौ छात्रौ अपठताम्। वदतु अग्रे। तौ छात्रौ पुस्तकं पठितवन्तौ। तौ छात्रौ पुस्तकम् अपठतां, तौ छात्रौ पुस्तकं पठितवन्तौ। स्त्रीलिङ्गे ते छात्रे पुस्तकम् अपठताम्। ते छात्रे पुस्तकम् अपठितवत्यौ। पठितवत्यौ। केवलं पठितवत्योः वदामः तदा शुद्धं भवति वाक्यं। पठितवत्यो सम्यक्। अग्रे पठितवत्यौ। मध्यम पुरुषे, प्रथम पुरुषे अभवत् प्रयोगः। मध्यम पुरुष युवां पुस्तकम् अपठतम्। युवां पुस्तकं पठितवन्तौ। पुल्लिङ्गे मध्यम पुरुषे अपि पठितवन्तौ, सम्यक्। प्रथम पुरुषे अपि पठितवन्तौ, पुनः उत्तम पुरुषे अपि पठितवन्तौ, द्विवचने भवति। स्त्रीलिङ्गे वदतु युवां पुस्तकम् अपठतम्। युवां पुस्तकं पठितवन्तौ। पठितवत्यौ। आवां पुल्लिङ्गे आवां पुस्तकम् अपठाव। आवां पुस्तकं पठितवन्तौ। स्त्रीलिङ्गे आवां पुस्तकम् अपठाव। आवां पुस्तकं पठितवत्यौ। नहीं, यहाँ केवलं पठितवत्यौ। यथा नदी नद्यो नद्यः वदामः, तथैव पठितवती पठितवत्यौ पठितवत्यः। अतः पठितवत्यो अत्र। अब हिंदी में यदि कहें कि वे दोनों छात्र पुस्तक पढ़ लिए, जिसे संस्कृत में हम सबों ने कहा कि तौ छात्रो पुस्तकम अपठताम। इसी अपठताम को न बोल करके तो वतु यदा प्रयोग हम लोग करेंगे तो सीधा सीधी कह देंगे कि तो छात्रो पुस्तकम पठितवन्तो। जो छात्र संस्कृत में नहीं समझ पाएंगे उनके लिए हिंदी में ऐसे ही समझाना होगा। वे दो छात्र पुस्तक पढ़ लिए, वे दोनों छात्र, तो छात्रो पुस्तकम पठितवन्तो। एक तो ये हो गया, एकम तो छात्रो पुस्तकम अपठताम। वही स्त्रीलिंग में अपठताम तो होता है, किंतु यहाँ चेंज हो जाएगा। तो वतु प्रत्यय से यदा प्रयोगम कुर्मः तत्र परिवर्तनं भवति। पठितवत्यो इति ध्यानेन। तो पठितवती एकवचने, द्विवचने पठितवत्यो, बहुवचने पठितवत्यः। तो एवं प्रकारेण, किंतु उत्तम मध्यम पुरुषे तथा उत्तम पुरुषे, सर्वत्र मध्यम पुरुषे अथवा उत्तम पुरुषे तथैव यथा पठितवन्तो प्रथम पुरुषे भवति, तथैव मध्यम पुरुषेपि, तथैव उत्तम पुरुषे, द्विवचने तथैव बहुवचनेपि तथैव। अग्रे बहुवचनस्य प्रयोगं कुर्मः। यथा ते बालकाः पुस्तकम् अपठन्। वदतु। ते बालकाः पुस्तकं पठितवन्तः। ताः बालिकाः पुस्तकम् अपठन्। ताः बालिकाः पुस्तकं पठितवत्यः। यूयं पुस्तकम् अपठत। यूयं पुस्तकं पठितवन्तः। यूयं पुस्तकं पठितवत्यः। वयं स्त्रीलिङ्गे। पुस्तकम् अपठामो। वयं पुस्तकं पठितवन्तः। स्त्रीलिङ्गे वयं पुस्तकं पठितवत्यः। बहु सम्यक्,
शोभनम्। इदानीम् अहं यद् लिखामि तद् कृपया वदिष्यन्ति। दृश्यते? दृश्यते। आम्, वदतु। पठितवान्, पठितवन्तौ, पठितवन्तः, शोभनम्। पठितवती, पठितवत्यौ। आम् आम्, बहु सम्यक्। अग्रे बहुवचन में पठितवत्यः। पठितवत्यः, एतत् ध्यानं दातव्यम्। पठितवत्यः। अब मध्यम पुरुषे उत्तम पुरुषेपि तथैव भवति। त्वं पठितवती, तुम पुस्तक पढ़ी, त्वं पुस्तकं पठितवती। ध्यान दीजिएगा आप सब। लग लकार प्रयोग करेंगे तब तो दिक्कत, तत्र तु अपठः भवति, किंतु तत्र परिवर्तनं भवति लङ् लकारे, अत्र परिवर्तनं न। अत्र त्वं पठितवती, त्वं पठितवान्, अत्र केवलं वान् और वति परिवर्तनं। पुल्लिंगे वान्, स्त्रीलिंगे वति। त्वं पठितवती, युवां पठितवत्यो, यूयं पठितवत्यः। अहं पठितवान्, पुल्लिंगे। आवां पठितवन्तो, वयं पठितवन्तः। सम्यक्। अहं पुल्लिंगे वदामि, भवत्यः स्त्रीलिंगे। अहं पठितवान्, वदतु। अहं पठितवती। आवां पठितवन्तौ। आवां पठितवत्यौ। वयं पठितवन्तः। वयं पठितवत्यः। बहु सम्यक्। अहं पत्रं लिखितवान्। अहं पत्रं लिखितवती। आवां पत्रं लिखितवन्तौ। आवां पत्रं लिखितवत्यौ। उत्तमं। वयं पत्रं लिखितवन्तः। वयं पत्रं लिखितवन्तः वत्यः। लिखितवत्यः। लङ् लकारतः क्तवतु प्रत्ययान्ते परिवर्तनं। लङ्गी भवति, लङ्गी अर्थात लङ् लकारे प्रथम पुरुषे अपठत्, अपठताम्, अपठन्। पुल्लिंगेपि अपठत्, स्त्रीलिंगेपि अपठत्। एकवचनेपि तथैव, द्विवचनेपि तथैव, बहुवचनेपि अपठत्, अपठताम्, अपठन्। किन्तु यदा क्तवतु प्रत्ययस्य प्रयोगं कुर्मः तर्हि क्तवतु प्रत्ययान्ते पठितवान्, पठितवन्तो, पठितवन्तः। वदतु। पठितवान्, पठितवन्तो, वदतु। पठितवन्तः, पठितवती, पठितवत्यौ, पठितवत्यः। मध्यम पुरुषे किमस्ति? अपठः, वदतु। अपठः, अपठतम्, अपठत्। अपठत पूर्णमस्ति, त। अपठत। अत्र त्वं युवां यूयम् इति प्रयोगं कृत्वा वदतु। त्वम् अपठः, वदतु। त्वम् अपठः, युवाम् अपठतम्, यूयम् अपठत। शोभनं, बहु सम्यक्, उत्तमम्। अग्रे त्वं पठितवान्, वदतु। त्वं पठितवान्, युवां पठितवन्तौ, यूयं पठितवन्तः। बहु सम्यक्। त्वं पठितवती, युवां पठितवत्यौ, यूयं पठितवत्यः। उत्तम। इदानीम् उत्तम पुरुषे अहं, वदतु। अहम् अपठम्, आवाम् अपठाव, वयम् अपठाम। अहं पठितवान्, आवां पठितवन्तौ, वयं पठितवन्तः। अहं पठितवती, आवां पठितवत्यौ, वयं पठितवत्यः। बहु सम्यक्, उत्तमम्। एवं प्रकारेण वयं प्रयोगं कुर्मः। संक्षेपेण अत्र अस्ति न, यथा लिखितं सः अपठत्, तो अपठताम्, ते अपठन्। पुल्लिंगे। स्त्रीलिंगे सा अपठत्, ते अपठताम्, ताः अपठन्। अहं वदामि लङ् लकारस्य प्रयोगं कृत्वा भवती
तवतु प्रत्ययस्य। सः अपठत्, सः पठितवान्, तौ अपठताम्, तौ पठितवन्तौ, ते अपठन्, ते पठितवन्तः। स्त्रीलिंगे स्त्रीलिंगे ताः सा पठितवत्यः। पूर्वं सा अपठत्, पूर्वं सा पठितवती, ते अपठताम्, ते सा पठितवत्यो, ते पठितवत्यौ, ताः ताः अपठन्। पठितवत्यः। सो त्वम् अपठः, त्वं पठितवान्, स्त्रीलिंगे त्वं पठितवती, युवां पठितवन्तौ, यूयं पठितवन्तः। स्त्रीलिंगे त्वं पठितवती, युवां पठितवत्यौ, यूयं पठितवत्यः। बहु सम्यक्। अहम् अपठम्, अहं पठितवती, आवां पठितवत्यौ, वयं पठितवत्यः। सो पुल्लिंगे अहं पठितवान्, आवां पठितवन्तौ, वयं पठितवन्तः। अत्र अत्रैव समापयामः। श्वः पुनः वयं अथवा अग्रिमे क्रमे प्रयोगं कुर्मः वाक्यस्य। किं या एतत् केवलं समापयामः। अभ्यासः अस्ति 22+100 गोपालः ग्रामम् अगच्छत्। गोपालः ग्रामं गतवान्, छात्रः अनमत्, छात्रः नतवान्, भक्तः अस्तौत्, भक्तः स्तुतवान्, रामः सीताम् ऐच्छत्, रामः सीताम् इष्टवान्, शिष्याः गुरुम् अपृच्छन्, शिष्याः गुरुं पृष्टवन्तः, मार्जारौ मूषकम् अखादताम्, मार्जारौ मूषकं खादितवन्तौ, रमेशः श्लोकम् अलिखत्, रमेशः श्लोकं लिखितवान्, शिवः पार्वतीम् अनयत्, शिवः पार्वतीं नीतवान्। बहु सम्यक्। विष्णुः गजम् अरक्षत्, विष्णुः गजं रक्षितवान्, पुत्राः पितरम् अवदन्, पुत्राः पितरम् उदितवन्तः, पुत्राः पितरम् उदितवन्तः। कर्म करौ कार्यं कुरुताम्, कर्म करौ कार्यं कृतवन्तौ। शोभनम्। अत्रापि तथैव सर्वाणि क्रियापदानि सन्ति एव। सम्यक् स्तुतवान्, खादितवन्तौ, रक्षितवान्, पृष्टवान्, अत्र एव लेखनीयम्। एवं प्रकारेण शुद्धतया वयं प्रयोगं कृतवन्तः। भवती बहु शुद्धतया उक्तवती। शान्तिमन्त्रेण समापयामः। यदि कश्चित् प्रश्नः, काचित् शङ्का चेत् पृच्छतु। सम्यक्। महोदय मार्जरो क्या होता है? मार्जरो मार्जारः बिल्ली। मार्जारः हाँ, अस्य अर्थम् अपि जानातु। कुत्र आसीत् मार्जारः? अत्रैव आसीत् न? किम् आसीत्? वाक्यं किम् आसीत्? मूषकं हाँ, मार्जारः मुस्कम खादितवान्। खादितवती, बिडाल जो है पुल्लिंग वाला, उसने चूहा को खाया। मार्जारः, ठीक है। बिडालः पर्याय शब्दः। बिडालः मुस्कम खादितवान्। स्पष्टं? आम् महोदय, हम बहु सम्यक्। स्पष्ट। इतोपि प्रश्नः अस्ति वा? नास्ति?
नास्ति महोदय। नास्ति प्रश्नः। तर्हि शोभनं शान्तिमन्त्रेण समापयामः। वदन्तु सर्वे। सर्वे ॐ भवन्तु भवन्तु सुखी, सुखिनः सर्वे सर्वे सन्तु सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। नमो नमः सर्वेभ्यः। नमो शुभरात्रि। नमः महोदय। पुनर्मिलामः। शुभ शुभमिलामः।